ನಮಸ್ಕಾರ ಎಲ್ರಿಗೂ. ಆದಿತ್ಯವಾರದ ಈ ದಿನದಂದು ನಾವು ಶ್ರೀ ಸೂರ್ಯದೇವರ ಒಂದು ಸನಾತನ ಮತ್ತು ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಕೇಳುವ. ಈ ಮಂತ್ರವನ್ನು ಋಗ್ವೇದದಿಂದ ತೆಗೆದುಕೊಂಡಿರುವುದು ಮತ್ತು ಈ ಮಂತ್ರದ ಹೆಸರು ಶ್ರೀ ಸೂರ್ಯಸ್ತುತಿ ಮಂತ್ರ. ಈ ಆದಿತ್ಯವಾರದ ವಿಶೇಷತೆ ಅಂದರೆ ಇವತ್ತು ವೃದ್ಧಿಯೋಗ ಇದೆ. ಈ ದಿನ ನಾವು ಈ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ಪೂರ್ತಿ 108 ಬಾರಿ ಕೇಳಿದ್ರೆ ಕಣ್ಣಿನ ಮತ್ತು ಹೃದಯದ ಆರೋಗ್ಯ ರಕ್ಷಣೆಯಾಗ್ತದೆ. ಬದುಕಿನಲ್ಲಿರುವ ಅಂಧಕಾರ ದೂರವಾಗಿ ಬದುಕಿನಲ್ಲಿ ಬೆಳಕು ಹರಿದು ಬರುತ್ತದೆ. ಸಕಲ ಪಾಪಕರ್ಮಗಳು ನಾಶವಾಗುತ್ತವೆ. ವೈಭವ, ಸಿರಿಸಂಪತ್ತು, ಪ್ರಖ್ಯಾತಿ ಮತ್ತು ಗೆಲುವು ಪ್ರಾಪ್ತಿಯಾಗ್ತದೆ. ಸೂರ್ಯದೇವರಿಂದ ಜಾತಕದಲ್ಲಿ ದೋಷ ಉತ್ಪನ್ನವಾಗ್ತಿದ್ರೆ ಅದು ಕೂಡ ನಿವಾರಣೆಯಾಗ್ತದೆ ಮತ್ತು ಶುಭ ಫಲಗಳೇ ಪ್ರಾಪ್ತಿಯಾಗ್ತವೆ. ಮಂತ್ರ ಕೇಳುವ ಮೊದಲು ಶ್ರೀ ಸೂರ್ಯದೇವರ ಮತ್ತು ಶನಿದೇವರ ಒಂದು ಸರಳ ಕಥೆಯನ್ನು ಕೇಳುವ. ಛಾಯಾತಾಯಿ ಗರ್ಭಿಣಿಯಾಗಿದ್ದಾಗ ಅವರು ಶಿವದೇವರನ್ನು ಕುರಿತು ಘೋರ ತಪಸ್ಸು ಮಾಡಿದ್ರು. ಈ ಕಾರಣದಿಂದ ಅವರಿಗೆ ಹುಟ್ಟಿದ ಮಗು ಕಪ್ಪಗಾಗಿತ್ತು. ಆ ಮಗುವೇ ಶನಿದೇವರು. ಶನಿದೇವರ ಬಣ್ಣವನ್ನು ನೋಡಿ ಸೂರ್ಯದೇವರು ಛಾಯಾತಾಯಿಯನ್ನು ಅವಮಾನಿಸಿ ಇದು ನನ್ನ ಮಗುವಲ್ಲ ಎಂದು ಹೇಳಿದರು. ಆಗ ನವಜಾತ ಶಿಶುವಾದ ಶನಿದೇವರು ಸೂರ್ಯದೇವರ ಮೇಲೆ ವಕ್ರದೃಷ್ಟಿಯನ್ನು ಬೀರಿದರು. ಆ ಕೂಡಲೇ ಸೂರ್ಯದೇವರ ಮೈಯಲ್ಲಿದ್ದ ತೇಜಸ್ಸು ನಶಿಸಿ ಹೋಯಿತು. ಅವರ ರಥ ನಿಂತು ಹೋಯಿತು ಮತ್ತು ರಥದ ಕುದುರೆಗಳು ಬಲಹೀನವಾದವು. ಆಗ ಅಲ್ಲಿ ಶಿವದೇವರು ಪ್ರತ್ಯಕ್ಷರಾಗಿ ಸೂರ್ಯದೇವರಿಗೆ ನಿಜವಾದ ಕಥೆಯನ್ನು ಹೇಳಿದರು. ಇದನ್ನು ಕೇಳಿ ಸೂರ್ಯದೇವರು ಕ್ಷಮೆಯಾಚಿಸಿದರು ಮತ್ತು ಅವರಿಗೆ ಅವರ ಮುಂಚಿನ ತೇಜಸ್ಸು ಮತ್ತು ಕಾರ್ಯನಿರತವಾದ ರಥ ಹಿಂದಿರುಗಿ ಸಿಕ್ಕಿತು. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ ದುರ್ಲಭ ಎಂದರೇನು ಎಂದು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಎ ಅಪರೂಪ. ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಲಲಿತಾ ಗಾಂವ್ಕರ್. ಲಲಿತಾ ಅವರೇ ಭಕ್ತಿ ಮಾಡುವುದನ್ನು ಬಿಡ್ಬೇಡಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ. ಎಷ್ಟು ಪ್ರಮುಖ ವೇದಗಳಿವೆ? A 1, B 2, C 3, D 4. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಋಗ್ವೇದೀಯ ಶ್ರೀ ಸೂರ್ಯಸ್ತುತಿ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ ನಮೋ ಸೂರ್ಯದೇವ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ಉದ್ವಯಂ ತಮಸಸ್ಪರಿ ಜ್ಯೋತಿಷ್ ಪಶ್ಯಂತ ಉತ್ತರಂ ದೇವಂ ದೇವತ್ರಾ ಸೂರ್ಯಂ ಅಗನ್ಮ ಜ್ಯೋತಿರುತ್ತಮಂ ಉದಗಾದಯಮಾದಿತ್ಯೋ ವಿಶ್ವೇನ ಸಹಸಾ ಸಹ. ಉದ್ವಯಂ ತಮಸಸ್ಪರಿ ಜ್ಯೋತಿಷ್ ಪಶ್ಯಂತ ಉತ್ತರಂ ದೇವಂ ದೇವತ್ರಾ ಸೂರ್ಯಂ ಅಗನ್ಮ ಜ್ಯೋತಿರುತ್ತಮಂ ಉದಗಾದಯಮಾದಿತ್ಯೋ ವಿಶ್ವೇನ ಸಹಸಾ ಸಹ. ಉದ್ವಯಂ ತಮಸಸ್ಪರಿ ಜ್ಯೋತಿಷ್ ಪಶ್ಯಂತ ಉತ್ತರಂ ದೇವಂ ದೇವತ್ರಾ ಸೂರ್ಯಂ ಅಗನ್ಮ ಜ್ಯೋತಿರುತ್ತಮಂ ಉದಗಾದಯಮಾದಿತ್ಯೋ ವಿಶ್ವೇನ ಸಹಸಾ ಸಹ. ಉದ್ವಯಂ ತಮಸಸ್ಪರಿ ಜ್ಯೋತಿಷ್ ಪಶ್ಯಂತ ಉತ್ತರಂ ದೇವಂ ದೇವತ್ರಾ ಸೂರ್ಯಂ ಅಗನ್ಮ ಜ್ಯೋತಿರುತ್ತಮಂ ಉದಗಾದಯಮಾದಿತ್ಯೋ ವಿಶ್ವೇನ ಸಹಸಾ ಸಹ. ಉದ್ವಯಂ ತಮಸಸ್ಪರಿ ಜ್ಯೋತಿಷ್ ಪಶ್ಯಂತ ಉತ್ತರಂ ದೇವಂ ದೇವತ್ರಾ ಸೂರ್ಯಂ ಅಗನ್ಮ ಜ್ಯೋತಿರುತ್ತಮಂ ಉದಗಾದಯಮಾದಿತ್ಯೋ ವಿಶ್ವೇನ ಸಹಸಾ ಸಹ. ಉದ್ವಯಂ ತಮಸಸ್ಪರಿ ಜ್ಯೋತಿಷ್ ಪಶ್ಯಂತ ಉತ್ತರಂ ದೇವಂ ದೇವತ್ರಾ ಸೂರ್ಯಂ ಅಗನ್ಮ ಜ್ಯೋತಿರುತ್ತಮಂ ಉದಗಾದಯಮಾದಿತ್ಯೋ ವಿಶ್ವೇನ ಸಹಸಾ ಸಹ. ಉದ್ವಯಂ ತಮಸಸ್ಪರಿ ಜ್ಯೋತಿಷ್ ಪಶ್ಯಂತ उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सह। उद्वयं तमसस्परि ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सह। उद्वयं तमसस्परि ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सह। उद्वयं तमसस्परि ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सह। उद्वयं तमसस्परि ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सह। उद्वयं तमसस्परि ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सह। उद्वयं तमसस्परि ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सह। उद्वयं तमसस्परि ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सह। उद्वयं तमसस्परि ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सह। उद्वयं तमसस्परि ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सह। उद्वयं तमसस्परि ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सह। उद्वयं तमसस्परि ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सह। उद्वयं तमसस्परि ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सह। उद्वयं तमसस्परि ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सह। उद्वयं तमसस्परि ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सह। उद्वयं तमसस्परि ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सह। उद्वयं तमसस्परि ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सहा उद्वयं तमसस्परि ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सहा उद्वयं तमसस्परि ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सहा उद्वयं तमसस्परि ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सहा उद्वयं तमसस्परि ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सहा उद्वयं तमसस्परि ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सहा उद्वयं तमसस्परि ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सहा उद्वयं तमसस्परि ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सहा उद्वयं तमसस्परि ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सहा उद्वयं तमसस्परि ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सहा उद्वयं तमसस्परि ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सहा उद्वयं तमसस्परि ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सहा उद्वयं तमसस्परि ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सहा उद्वयं तमसस्परि ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सहा उद्वयं तमसस्परि ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सहा उद्वयं तमसस्परि ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सहा उद्वयं तमसस्परी ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम् उदगादयमादित्यो विश्वेन सहसा सहा उद्वयं तमसस्परी ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम् उदगादयमादित्यो विश्वेन सहसा सहा उद्वयं तमसस्परी ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम् उदगादयमादित्यो विश्वेन सहसा सहा उद्वयं तमसस्परी ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम् उदगादयमादित्यो विश्वेन सहसा सहा उद्वयं तमसस्परी ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम् उदगादयमादित्यो विश्वेन सहसा सहा उद्वयं तमसस्परी ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम् उदगादयमादित्यो विश्वेन सहसा सहा उद्वयं तमसस्परी ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम् उदगादयमादित्यो विश्वेन सहसा सहा उद्वयं तमसस्परी ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम् उदगादयमादित्यो विश्वेन सहसा सहा उद्वयं तमसस्परी ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम् उदगादयमादित्यो विश्वेन सहसा सहा उद्वयं तमसस्परी ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम् उदगादयमादित्यो विश्वेन सहसा सहा उद्वयं तमसस्परी ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम् उदगादयमादित्यो विश्वेन सहसा सहा उद्वयं तमसस्परी ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम् उदगादयमादित्यो विश्वेन सहसा सहा उद्वयं तमसस्परी ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम् उदगादयमादित्यो विश्वेन सहसा सहा उद्वयं तमसस्परी ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम् उदगादयमादित्यो विश्वेन सहसा सहा उद्वयं तमसस्परी ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम् उदगादयमादित्यो विश्वेन सहसा सहा उद्वयं तमसस्परी ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम्। अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सहा उद्वयं तमसस्परि ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सहा उद्वयं तमसस्परि ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सहा उद्वयं तमसस्परि ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सहा उद्वयं तमसस्परि ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सहा उद्वयं तमसस्परि ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सहा उद्वयं तमसस्परि ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सहा उद्वयं तमसस्परि ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सहा उद्वयं तमसस्परि ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सहा उद्वयं तमसस्परि ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सहा उद्वयं तमसस्परि ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सहा उद्वयं तमसस्परि ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सहा उद्वयं तमसस्परि ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सहा उद्वयं तमसस्परि ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सहा उद्वयं तमसस्परि ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सहा उद्वयं तमसस्परि ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सहा उद्वयं तमसस्परि ज्योतिष्पश्यन्त। उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सहा। उद्वयं तमसस्परि ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सहा। उद्वयं तमसस्परि ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सहा। उद्वयं तमसस्परि ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सहा। उद्वयं तमसस्परि ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सहा। उद्वयं तमसस्परि ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सहा। उद्वयं तमसस्परि ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सहा। उद्वयं तमसस्परि ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सहा। उद्वयं तमसस्परि ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सहा। उद्वयं तमसस्परि ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सहा। उद्वयं तमसस्परि ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सहा। उद्वयं तमसस्परि ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सहा। उद्वयं तमसस्परि ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सहा। उद्वयं तमसस्परि ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सहा। उद्वयं तमसस्परि ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सहा। उद्वयं तमसस्परि ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सहा। उद्वयं तमसस्परि ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सहा उद्वयं तमसस्परि ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सहा उद्वयं तमसस्परि ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सहा उद्वयं तमसस्परि ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सहा उद्वयं तमसस्परि ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सहा उद्वयं तमसस्परि ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सहा उद्वयं तमसस्परि ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सहा उद्वयं तमसस्परि ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सहा उद्वयं तमसस्परि ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सहा उद्वयं तमसस्परि ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सहा उद्वयं तमसस्परि ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सहा उद्वयं तमसस्परि ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सहा उद्वयं तमसस्परि ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सहा उद्वयं तमसस्परि ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सहा उद्वयं तमसस्परि ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सहा उद्वयं तमसस्परि ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सह। उद्वयं तमसस्परि ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सह। उद्वयं तमसस्परि ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सह। उद्वयं तमसस्परि ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सह। उद्वयं तमसस्परि ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सह। उद्वयं तमसस्परि ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सह। उद्वयं तमसस्परि ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सह। उद्वयं तमसस्परि ज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यम् अगन्मा ज्योतिरुत्तमम्। उदगादयमादित्यो विश्वेन सहसा सह।